कल्याण विश्वद कल्याण वेंकटेश कल्याण विश्वद कल्याण
नमो वेङ्कटेशाय कांताय कल्याण निधये निधयेर्दिनां श्रीवेंकट निवासाय श्रीनिवासाय ते नमः। श्रौत स्मार्त आदिकं कर्म निखिलं येन सूत्रितं तस्मै समस्त
वेदार्ध विदे विकनसे नमः श्रुति स्मृति नदीपूर्णं शास्त्रकल्लोल शंकुलं विष्णुभक्ति युदकं शुद्धं वंदे श्री विकनोर्नवं श्री गोविंद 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 अद्य श्री महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्री श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे श्री आदिवराह क्षेत्रे वेंकटाचले श्री श्रीनिवास स्वामिनः दिव्य सन्निधौ कल्याण मंडपे अस्मिन् वर्तमानेन व्यावहारिक चांद्रमानेन प्रभवादि षष्ठी संवत्सराणां मध्ये शुभ नक्षत्र शुभ योग शुभ करण एवं गुण विशेषण विशिष्टायाम अस्याम शुभ तिथौ श्री श्रीनिवास स्वामिनः प्रीत्यर्थम मम ఇప్పుడు మీ యొక్క గోత్రము మీ యొక్క పేరు మీ భార్య పేరుని మీ పిల్లల పేర్లుని మీ కుటుంబ సభ్యుల పేరుని సహా కుటుంబంగా చెప్పుకోవాలి మీ యొక్క కోరికలను ప్రార్థనలు మనసులో స్వామివారికి వినించవలసినది చెప్పండి సహ కుటుంబానాం క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫల పురుషార్థ సిద్ధ్యర్థం సత్సంతాన सौभाग्य सिद्ध्यर्थम राजद्वारे राजमुखे सर्वकार्य आनुकूल्य सिद्ध्यर्थम श्री श्रीनिवास स्वामिनः करुणा कटाक्ष वीक्षण परिपूर्ण अनुग्रह सिद्ध्यर्थम लोकक्षेमार्थम श्रीभूमि नीला समेतस्य श्री श्रीनिवास स्वामिनः वैवाहिक कल्याणोत्सवं श्री वैकानस दिव्य आगमोक्त प्रकारेण अहम आचार्य मुखेन कारयिष्ये सर्वं श्री श्रीनिवासार्पितमस्तु ఏడుకొండలవాడ వెంకటరమణ గోవింద
वर्धयन्तः शतं जीवेम शरदस्य वीराः इदं ब्रह्म पुनीमहे ब्रह्मा पुनातु निरुपमगुणसिन्धुर्नित्यलक्ष्मी समेतो निखिलनिगमवेद्यो निस्तुलो वेङ्कटेशः निजचरणसमर्च्यासक्तभक्तौ गरक्षि निवसतु हृदये मे स्वाङ्घ्रिभक्तिं विदन् शुक्लां वरदरं विट्टं चतुर्वर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तयेत् तदेव लग्नं सुधिरं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे ते गुरुं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयोर्भूति ध्रुवाणी धर्मधर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमदन्नित्यं प्रजामि शरणं हरिं लाभस्तेषां जगस्तेषां कुतस्तेषां पराभवः येषामिन्दे वृतस्यामोर्धगस्तो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूजो भूजो नमाम्यहं प्राणानायं याक् ॐ भूः अद्य मया पूर्वोक्त एवं गुणवचेतनविट्टायामस्यां सुपतितौ अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदे पुरुषोत्तमस्य श्रीमदखिलाण्डकोटिब्रह्माण्डनायकस्य श्रीभूमिनीलासमेत श्रीश्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गुं शुद्धिपुण्याः वाचनं करिष्ये आदौ निर्विघ्नेन प्रसमावाप्त्यर्थं विश्वक्षेणाराधनं करिष्ये ततः कलशाराधनं करिष्ये दारादत्तत्सुतमानसेषु सरत्सरित्सु परिपूरितेषु अभोमिगुण्डं प्रतिपादयिष्ये गृणोमि दत्ताकुं सुचरकुं सुचर्म इदमापश्वा शुभतमाश्यान्ता चान्ततमाशुभा शुभतमाः पूताः पूततमा पुण्या पुण्यतमा मेद्य मेद्यतमा अमृतामृतरसाः पूताः ब्रह्म पवित्रेण पूताः सूर्यस्य रश्मिभिः एते शतं वर्णये दहत्रं यज्ञयाः पाशा विददाः पुरुत्राः तेभ्यो न इन्द्रस्य विदोतु विष्णुर्विश्वे देवा मुञ्चन्तु मरुतस्वस्य ॐ भू वरुणमावाहयामि प्रचेतसमावाहयामि रक्ताम्बरधरमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः इदमासन वरुणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि वरुणाय नमः पुण्यपुष्पैः पूजयामि वरुणाय नमः गुलोपहार निवेदयामि ताम्बूलं समर्पयामि वरुणाय नमः सर्वोपचारान् समर्पयामि सुप्रीत सुप्रसन्नो वरदो भवतु वोमाग्ने जोजस्मात् वदामहे त्वा विश्वे सदात्वन्महितो न शम्भो वैराजन्ते सुखदन्निदत्तां प्रैषामदेशो विबुधानामनादिः यामे सस्तान्दनिदान् ददातु ॐ विश्वक्षेणमावाहयामि शान्तमावाहयामि अरमावाहयामि अमितमावाहयामि नित्यानपायनमावाहयामि तद्दक्षिणे सूत्रवतीमावाहयामि वामे जयामावाहयामि विश्वक्षेणाय नमः इदमासन विश्वक्षेणाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि विश्वक्षेणाय नमः पुण्यपुष्पैः पूजयामि विश्वक्षेणाय नमः शान्ताय नमः हराय नमः अमिताय नमः नित्यानपायिने नमः सूत्रवत्यै नमः विश्वक्षेणाय नमः पुण्यपुष्पैः पूजयामि गुलोपहार निवेदयामि ताम्बूलं समर्पयामि सर्वोपचारान् समर्पयामि सुप्रीतः सुप्रसन्नो वरदो भवतु भवत्प्रणिज्ञः सुपुण्याहं करोमि कुरुष्म स्वस्तिद प्रोक्षितमस्तु अस्तु प्रजापतिप्रियतां प्रयतां प्रजापतिः श्यां यन्तगोराणि श्यां यन्तपापानि श्यां यन्तु ईदयः शुभानि वर्धन्तां वर्धन्तां शुभानि श्यां यन्तगोराणि श्यां यन्तपापानि श्यां यन्तु ईदयः शुभानि वर्धन्तां वर्धन्तां शुभानि श्यां यन्तगोराणि श्यां यन्तपापानि श्यां यन्त्वा ईदयः शुभानि वर्धन्तां वर्धन्तां शुभानि ॐ मतो देवावन्तनो यतो विष्णुर्विचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रयधानतदेवतं समो नमस्य बागुं सुरे त्रीणि पदां विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पुष्कतगितो वृतानि पुष्पते इन्द्रस्य यज्जस्तका तद्विष्णोः परमं पदकं तदा पश्यन्तु सूर्यः दिवे वचक्षुरादनं तद्विप्रासो विमन्यवो च कृवागुं तस्कमिन्ददे विष्णोर्यत्परमं पदं भद्रङ्करणे विष्णयाम देवा वस्यम्बस्य माक्षपर्यचित्राः स्त्रीरङ्गे एषुष्टुभागं सस्तनोभ्य विषयमदहितं यदायुः शतमिन्नशरदो अन्त्यदेवा यत्राणश्चक्राचरसन्तनूनाः पुत्रा सौयत्र पितरोपमन्ति मानो मध्यारे ऋषदा युद्गन्तो ओः अदितिर्ज्योतिरन्तरिक्षं अदितिर्माता सविता सुपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमतिर्जनित्वं यत्पुण्यन्नक्षत्रं तद्भट्कुर्वेदोपविशं
यदा वै सूर्य उदेति अधनक्षत्रण्येति यावद् यत्र जगन्यं पश्येत् तावत् कुर्वेत् कार्ये स्यात् पुण्याः एव कुरुते प्राणायाम्यामस्यां स्वदितो श्रीनिवासस्वामिनः वैवाहिकोसकन्मा पुण्यां स्वस्तिं भवन्तो प्रभवन्तो कर्मणे स्वस्ति बुद्धिं भवन्तो प्रभवन्तो कर्मरज्यतां वृद्धिः समृद्धिः पुण्याहं समृद्धिः या भोजट्टामजो भव स्थानवोर्जेतदातरा महेरणा जदक्षसे यो वस्यवदमोरदस्तस्य बाधकतेनः उषदेरव मातरः तस्मा अरङ्गमाम भोजश्चक्षजा यजुन्मद आपो जनयदाचनः पवमानस्सु वर्जनः पवित्रेण वितर्जनिः यः पोदासुपुनातुमा पुनन्तुमा देवजनाः पुनन्तमनवोदया पुनन्त विश्व आजवः जातवेद पवित्रवदे पवित्रेण पुनाहि मां शुक्रेण देवदीद्यत अग्ने कृत्वा कृतोगं वृणो यत्ते पवित्रमुच्चसे अग्ने विततमन्तराः ब्रह्मदेन पुनीमहे उपाभ्यां देवसविदः पवित्रेण सवेन च यः पावमाणीरज्येते ऋषिभिः संवृतं रसो तस्मै सरस्वते गृहे क्षीरकं सर्पिर्मदोदकं पावमाणी स्वस्तजनेः सुदघायुर्धश्च्युतः ऋषिभिः संवृतोर्जः ब्राह्मणेष्वमृतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तुम प्राजापत्यं पवित्र ततोद्यामकं हिरण्मयं तेन ब्रह्मविदोवजं भूतं ब्रह्म वणीमहे इन्द्रस्य नेते सहमा पुनातु सोमस्वस्यावरुणस्समेत्य यमो राजा प्रभिनामि पुनातु मां जातवेदा मूर्छयन्त्या पुनातु तत्संयोरावृणीमहे गातं जज्ञाय गातं जज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातुपेक्षिषं सन्नोऽस्तु द्विपदे षञ्चतुष्पदे ओं शान्ति शान्ति शान्तिः वरुणाय नमः विचक्षेणाय नमः पुनर्पाद्यर्घ्यं समर्पयामि वरुणाय नमः विचक्षेणाय नमः यदा सुखमदास्थानं प्रवेशयामि क्षोभनार्थं क्षेमाय पुनरागमनाय च
प्रतिदो श्री श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं रक्षाबन्धनपूजां च करिष्ये सन्नो निदत्तान् तपसो निदत्तान् स्वयं पृथग्ने मृतजे मृताज ओं भूशेषमावाहयामि नागराजमावाहयामि सत्शिरुषमावाहयामि अनन्तमावाहयामि शेषाय नमः इदमासनं शेषाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि शेषाय नमः पुण्यपुष्पैः पूजयामि शेषाय नमः गुलोपहार निवेदयामि ताम्बूलं समर्पयामि शेषाय नमः सर्वोपचारान् समर्पयामि ओं स्वस्ति नो मिमीतामश्विना भगः स्वस्ति देव्यतेतनर्वणाः स्वस्ति पोषासुरो ददातु नः स्वस्ति द्यावा पृथिवी सुचेतुनां स्वस्तये वायुरुपब्रवामहे सोमं स्वस्ति पुवनस्सयस्पतिः बृहस्पतिं सर्वागणं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्निः स्वस्तये देवावद्ब्रुवस्वस्तये स्वस्ति नो रुद्रपार्त्वं मासः स्वस्ति मित्रावरुणा स्वस्ति भद्रे रेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो अमृते कृते स्वस्ति पन्तामनुचरे वसूर्या चन्द्रमसामिव पुनर्ददाज्ञादासन्दमेमहि स्वस्तैनन्त्राक्टमनिट्टनेमिर्महद्भूतं वायसन् देवदानां ध्रुवन्ते राजा वरुणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं शुभगुं शुभ
श्रीपादस्वामिनः वैवाहिकोत्सकर्माङ्गम् औपासनाख्यो आकारकर्म करिष्ये एतोन्मिदृग्नालयं प्रोक्ष्य एतोन्मिन्द्रं स्तवां शुद्धं शुद्धेन साम्ना शुद्धैरुद्धैर्वा रुद्ध्वांसं शुद्ध आशीर्वा ममक्तो इन्द्रशुद्धो न आग शुद्ध शुद्धाभिरोतिभिः मय्यासिरस्तु मयि देवहूतिः दैव्याहोदारण्डपूर्वेरिट्टास्याम तनुवा सुवीरा आह उद्धन्यमानमस्यामेद्यपात्मानं यजमानस्य हन्तु शिवानः सन्तु पृथिवी तन्नो जाता पृथिवी दोकजाता पूदह्यतनेन सौम्या कृणद्वगं रचनाहोत विगुंसद तत्सवितुर्वरेण्यं वर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्थण्डिले भूमिमावाहयामि रेखाजा स्कन्दमावाहयामि रेखा गायत्र्या प्रोक्ष्य जातवेदो अग्निं गृहीत्वा जातवेदो भुवनस्य रेदो एहिदन्तदग्निनिश्यते अग्निमस्वस्तास्तेहव्यगम् शमी गर्भाजनयन्योमजोभूः कृतप्रदेको कृतजो निरग्ने कृतस्समिज्ञो कृतमस्यान्नम् कृतपृषस्वा सरितो ब्रह्मन् कृतं ब्रह्मन् सरिजा चक्षुदेवान् आयुर्दाग्ने अविशोजुषाणो कृतप्रदेको कृतजो निरेदे तत्स वितुर्वरेण्यं वर्गो देवस्य धीमहि धियो यो न प्रचोदयात् अदितेन मन्यस्वा नमदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसवितप्रसुवा ओं ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषेमदस्रुचो वेन आवह स बुद्ध्या उपवास्य वेट्टा पदस्तिवः ओं वो ब्रह्माणमावाहयामि प्रजापतिमावाहयामि हिरण्यगर्भमावाहयामि पितामहमावाहयामि ब्रह्मणे नमः इदमासनं सोमो देनकं सोमर्वन्तमाटिकं सोमो वीरङ्कर्मण्यं ददातु साधन्यं विदत्यगुं सभेयं विदुश्रवणं यो ददातु तस्मै सोममावाहयामि यज्ञाङ्गमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमाय नमः इदमासनं ब्रह्मसोमाय नमः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीं समर्पयामि ब्रह्मसोमाय नमः पुण्यपुष्पैः पूजयामि ब्रह्मसोमाय नमः सर्वोपचारान् समर्पयामि ब्रह्मन् प्रोक्षिष्यामि सोम प्रोक्षिष्यामि प्रोक्ष यज्ञं देवतावर्त यत्पुन्नाकस्य पुट्टेजमानोऽस्तु सप्त ऋषीणाकुं सुकृतां यत्रलोक तत्रे यज्ञं यजमानं च देहि ओं प्रोक्ष पात्रादादावमादाय पवित्रे एस्तो वैष्णव्येस्तो यज्ञजे एस्तो वाजभूतेस्तो विष्णो मनसा भूतेस्तो यज्ञस्य पावनेस्तः दिवेत्वा अन्तरिक्षायित्वा पृथिव्येत्वा पोषायित्वा स्वाहा देवेभ्यः आदित्यव्यञ्जनमसे पश्चिमतो विष्णोस्तूपोऽसि दक्षिणतो विष्णोस्तूपोऽसि उत्तरतो विष्णोस्तूपोऽसि प्राच्यां विष्णोस्तूपोऽसि श्रुतासि घृतासि ध्रुवासि तारुणासि विष्णुमावाहयामि महाविष्णुमावाहयामि सदा विष्णुमावाहयामि व्यापिनारायणमावाहयामि ब्रह्मं प्रणेष्यामि जमानवाचं यच्च सोम प्रणेष्यामि जमानवाचं यच्च प्रणयज्ञं देवतावर्तयित्वं नाकस्य पृष्ठे यजमानोऽस्तु सप्त ऋषीणाकुं सुकृतां यत्रलोक तत्रे मग्नं यजमानं च देहि ओं प्रणज कोपो जिनत्कुसवो जिनत्कु सव्यचिन्तान् द्विषः पात्राणि देव यज्जायि सव्यचिन्तान् द्विषः पात्राणि देव यज्जायि दक्षिणप्रदौ ब्राह्मेण तीर्थेन प्रजापतिमावाहयामीन्द्रमावाहयामग्निमावाहयामि सोममावाहयामग्निमावाहयामि सोममावाहयामि अग्निसोममावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि वसूनावाहयामि मृतानावाहयामि रुद्रानावाहयामि अभवस्पृश्या श्रीविष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि वरुणमावाहयामि आदित्यनावाश्विनमावाहयामि भूषणमावाहयामि कक्षमावाहयामि कक्षदेवतसोमावाहयामि औपासरज्ञमावाहयामि अग्निदेव विश्वान् देवानावाहयामि सर्वदेवानावाहयामि आद्यभागे प्रजापतिये जुष्टनिर्वपामि इंद्राय जुष्टनिर्वपामि अग्ने जुष्टनिर्वपामि सोमाय जुष्टनिर्वपामि अग्ने जुष्टनिर्वपामि सोमाय जुष्टनिर्वपामि अग्ने सोमाभ्याकुट्टनिर्वपामि प्रजापतिये जुष्टनिर्वपामि वसुभ्यो जुष्टनिर्वपामि रुभ्यो जुष्टनिर्वपामि रुद्रेभ्यो जुष्टनिर्वपामि अपोपस्पृश्य महाविष्णवे जुष्टनिर्वपामि बृहस्पते जुष्टनिर्वपामि मित्राय जुष्टनिर्वपामि वरुणाय जुष्टनिर्वपामि आदित्येभ्यो जुष्टनिर्वपामि सुभ्याकुट्टनिर्वपामि पूष्णे जुष्टनिर्वपामि कक्षाय जुष्टनिर्वपामि कक्षदेवत सोमाय जुष्टनिर्वपामि औपासनिज्ञाय जुष्टनिर्वपामि यज्ञदे विश्वेभ्यो देवेभ्यो जुष्टनिर्वपामि सर्वदेवेभ्यो जुष्टनिर्वपामि आद्यन्त प्रतिष्ठयामि ज्वलन्त प्रतिष्ठयामि अग्ने ज्योतिरसे समिधसे स्वाहा अमृतृणमसि वा ऋणमसे अन्तरितकं रक्ष अन्तरित आराधय प्रत्युष्टकं रक्ष प्रत्युष्ट आराधयः चिक्वति स्म पुनः त्वच्चिद्रेण पवित्रेण वस सूर्यस्य रश्मिभिः स्वाहा वाक्पति स्म पुनः त्वच्चिद्रेण पवित्रेण वस सूर्यस्य रश्मिभिः स्वाहा देवस्व पुनः त्वच्चिद्रेण पवित्रेण वस सूर्यस्य रश्मिभिः स्वाहा कलसम्पूर्ण समिधो गृहीत्वा मूलाज्ञां कृतं स्पर्शयित्वा अब्जच्च अक्षता आद्य
చెరుభిః ఇంద్రాయ నమః అగ్నయే నమః యమాయ నమః నిరుతయే నమః వరుణాయ నమః వాజవే నమః కుబేరాయ నమః ఈశానాయ నమః అగ్నయే నమః జాతవేదసే నమః సుహోజసే నమః అజరాప్రే నమః విజర్పణే నమః అగ్నిపురుషాయ నమః దిదేన మన్యస్మ అనుమతేన మన్యస్మ సరస్వతేన మన్యస్మ దేవసవితప్రసుభా బ్రహ్మన్ శుద్ధమాదాస్మా సమేత యస్మాః ఆగార ముహూర్తత్సు ముహూర్తోస్తు పరిదేన్ స్పృష్మా వాయువ్యాదాగ్నేయ అంతం ప్రజాపతయే స్మాః నైరుత్యాదీశాన అంతం ఇంద్రాయ స్మాః అగ్నయే స్మాః సోమాయ స్మాః అగ్ని సోమాభ్యా కుస్మా ప్రజాపతయే స్మాః బ్రహ్మణే స్మాః వసుభ్య స్మాః మసుభ్య స్మాః మరుభ్య స్మాః రుద్రేభ్య స్మాః అపోపస్పృశ్య శ్రీ మహావిష్ణవే స్మాః బృహస్పతయే స్మాః మిత్రాయ స్మాః వరుణాయ స్వాదిత్యేభ్య స్మాః శుభ్య కుస్మా పూష్ణే స్మాః కక్షాయ స్వాహ కక్షదేవత సోమాయ స్వాహ ఓపాసరజ్ఞాయ స్వాహ అగ్నిదేవేభ్యో దేవేభ్య స్వాహ సర్వదేవేభ్య స్వాహ చురుం సావిత్రా గృహీత్వా వ్యాహుతిర్జుహోదే ఓం భూ స్వాహ ఓం భువ స్వాహ ఓం సువస్మా ఓం భూర్భువస్సు వస్మాః అదితేన్మమగ్గుస్తాః అనుమతేన్మమగ్గుస్తాః దేవసవిద ప్రాసావీః ప్రాణానాయామ్స్యాం సుపతిదో శ్రీనివాసస్వామినః వైవాహికోత్సకర్మాంగం ఔపాసనాఖ్యో మంత్రలోపే క్రియాలోపే ద్రవ్యలోపే కాలవిపర్యాసే క్రమపర్యాసే న్యూనాతిరిక్త సర్వదోష ప్రాయశ్చిత్తార్థం అతో దేవాదివైష్ణం హోష్కే అదితేన మన్యస్మా అనుమతేన మన్యస్మా సరస్వతేన మన్యస్మా దేవసవిద ప్రసుభావం అతో దేవావందనాగిదా విట్రవిచక్రమే పృథివ్యా సప్తధామ విస్వాహ ఇదం విట్రవిచక్రమే త్రేదానదేపదం సమూఢమస్య భాగం శ్రేయ స్వాహ త్రీణి పదామచక్రమే విష్ణర్గోపాదాభ్యః తదో ధర్మాణి ధారయన్ స్వాహ విష్ణాకర్మాణి పశ్కదయదో వృతాని పస్పదే ఇంద్రస్వయుద్ధస్సగా స్వాహ తద్విష్ణో పరమం పదకం తదా పశ్యంతు శూరయः దివే వదక్షురాదగ్గు స్వాహ తద్విప్రాసో విపంచవోజా కృవాకం దస్కమిందదే విష్ణోర్యత్ పరమం పదగ్గు స్వాహ ఓం భూ స్వాహ ఓం భువస్మాకం సువస్వాహ ఓం భూర్భువస్సు వస్మాదితేన్మమగ్గుస్తానుమతేన్మమగ్గుస్తాః సరస్వతేన్మమగ్గుస్తాః దేవసవిద ప్రాసావీః ఒకరికొకరి అన్యోన్యము చూడరే ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే చెలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చెలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చెలువ సూర్య తేజపు పతిని మరలా చెలువ సూర్య తేజపు పతిని మరలా జలజాక్షంబుల సతియును జూచే జలజాక్షంబుల సతియును జూచే ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే తారని బింబాధరితో
చిలుక పలుకుల పలికే తారని బింబాధరితో రమణుడు కోరి చిలుక పలుకుల పలికే తోరపు మేఘపు తురుము విభునితో తోరపు మేఘపు తురుము విభునితో ఆరయ మయూరయానయు బలికే ఆరయ మయూరయానయు బలికే ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే పడతి దేహలత ప్రాణనాథుడిటు బొడలి చెమట చెరువుల పర్యంతం వందే గురు పరంపరాం అత భగవతో మహాపురుషస్య శ్రీమదాదినారాయణస్య అచింత్యాత్ పరిమితశక్త్యా ప్రియమానస్య మహాజలోకస్య మధ్యే పరిభ్రమమాణానామనేకకోటి బ్రహ్మాండానామ్యేకతమే పృథివ్యప్తేజో వాయువ్రాకాశహంకార మహదవ్యక్తాఖ్య సప్తావరుణైరావృతే अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराह कूर्मानन्ताष्ट दिग्गजो प्रविदिट्टिदानाम् अतल वितल सुतल महातल महातल पातालाख्य सप्तलोकानां मूर्ध्वभागे भूलोके भुवर्लोक सुवर्लोक महर्लोक जनोलोक तपोलोक सत्यलोकाख्य षल्लोकानामुदो भागे महानालाजमानस्य फणिराजश्चेजस्य सहस्रफणाफणिमण्डलमण्डिते ऐरावतपुण्डरीकवामन कुमुदाञ्जनपुष्पदन्त सार्वभौम अष्टदिग्दण्डि शुण्डाद्दण्डोद्दम्बिते अमरावते तेजोवते संयमन रक्षोवते सुन्दुमते गन्धवत्यलकामते जशोमते त्वत्वदेवपुरे विराजिते इन्द्राग्न्यमनिरुद्धवर्णवायुकुबेर ईशानाख्य अष्टलोकपालकपरिपालिते लोकान् लोकान् चलवलयिते लवणेक्षुरासर्पिर्दधिक्षेरशुद्धोदकाख्य सप्तान्नपरिवृते जम्बूप्लक्षकुशक्रौञ्चशाकशान् पुष्कराख्य सप्तद्वीपद्वीपिते माहेन्द्रमलय मद्वृक्षपारयात्राख्य सप्तकुलपर्वत विराजिते भारतकिं पुरुष हरिनामत भद्रास्मकेतुमाला हिरण्यकरमणकुकुरवर्षाख्यनववर्षाणां मध्ये भरतवर्षे भरतखण्डे महासरोरुहाकार पञ्चाशत्कोटि योजनविस्तीर्ण भूमण्डले लक्षयोजनविस्तीर्ण जम्बूद्वीपे दण्डकारुण्ये प्रजापतिक्षेत्रे कर्मभूमौ अवन्ते कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे कृष्णाकावेर्योर्मध्यप्रदेशे आदिवराहक्षेत्रे वेङ्कटाचले सकलदेवतासन्निधौ सकलजगत्त्रष्टुः परार्धयज्जीवनो ब्रह्मणो द्वितीयपरार्धे प्रथमवर्षे प्रथमपक्षे प्रथमे हनि द्वितीयाजामे एहजन्मनि च एतक्षरपर्यन्तं बाल्ययौवनकौमारवार्धकेषु रहसि प्रकाशे च आवृत्तनावृत्तमहापातकादि समस्तदुरक्षयार्थं तत्पूर्वेषां तथा परेषां मद्वंश्याणां मातृवंश्याणां सर्वेषां पितॄणां च कुम्भेपाकलोहितदामादिपसङ्गातः कालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यः वृत्तैस्थले सूर्यमण्डलपर्यन्तम् आमोद ब्रह्मोद संहोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्यमिति चतुर्विधमोक्षफलसिद्ध्यर्थं श्रीलक्ष्मीनारायणप्रीत्यर्थं भृगुमरी चित्रकस्य पादिभिः कोटिचातुर्लक्षप्रणानेन दिव्यवैदिकविधानेन नानाविधशास्त्रोक्तमार्गेण वेदोक्तप्रकारेण विघ्नसोक्तप्रकारेण हेमाद्रकन्यादानफलावाप्त्यर्थं कन्यादानं करिष्ये। अस्य श्रीमदादिनारायणस्य अनेककोटिब्रह्माण्डनायकस्य अनन्तकल्याणगुणगणकगाम्भीर्यस्य दिव्यमङ्गलविग्रहस्य शङ्खचक्रगदापद्माङ्कित कोटिसूर्यप्रकाशस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैगानसमगवस्यास्त्रोक्तमार्गेण आङ्गेन च भारस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य पञ्चविधव्योः प्रवर्तमानस्य परतद्विभवव्योऽन्तर्यामि अर्चावतारस्वरूपस्य श्रीमहाविष्णोः परब्रह्मणोन्नत्रे आङ्गेन च भारस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित
भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृतिस्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयोक्षादिवसाद् उत्पस्थितलयकारणभूतस्य श्रीमहाविष्णोः परवासुदेवशर्मणः पौत्राज आङ्गीरस भारस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवता निकुटमकुटमणिगण विजृंभित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायण शर्मणः पुत्राज आङ्गीरस भारस्पत्य भारद्वाज त्रयारुषेय प्रवरान्वित भारद्वाज गोत्रोद्भवाज भक्तलोक परिपालनाज किरीटहार केयूर दिव्याभरण भूषिताज दिव्य कौस्तुभालंकृताज दिव्य पीतांबरधराज दिव्यमाल्योशोभिताज प्रपन्न पारिजाताज निजावताराज स्वर्ण गरुड़ वाहनारूढ़ाज अचिंत्यात्मक नित्य यौवन स्वभाव लावण्य तेजो रत्नाकराज अखिल शाखाध्यायिनौ अखिल लोक पवित्र गोत्राज श्रवण नक्षत्रे मकर रासौ जाताज श्री श्रीनिवास स्वामी परब्रह्मणे वराज ऋग्यजुष्यामादर्वण सकल वेदाध्यायिनीं भार्गवत्यो नौप्नुवोण अर्ववेदल पंचारुषेय प्रवरान्वित भार्गवस गोत्रोद्भवीं सर्वालंकारवतीं सुरांगना संसेवित पादारविंद श्री महाविष्णोः वक्षस्थल निवासिनीं आनंद गुणात्मिका मूल प्रकृतिरूपां उत्तरफल्गुनी नक्षत्रे कन्या रासो जातां भृगो संकल्पतनयाम् इमां श्रीदेवी नाम्नीं कन्यां वृणीमहे वृणीत्वं धास्यामि ऋग्यजुष्यामादर्वण सकल वेदाध्यायिनीं कास्यमावत्सारणैर्ध्रुवत्रयारुषेय प्रवरान्वित काश्यपस गोत्रोद्भवीं सर्वालंकारवतीं सुरांगना संसेवित पादारविंद श्री महाविष्णोः अत्यंत मनोहरीं अत्यंत सौंदर्यवतीं रेवती नक्षत्रे मीनरासो जातां कश्यप प्रजापते संकल्पतनयाम् इमां भूदेवी नाम्नीं कन्यां वृणीमहे वृणीत्वं धास्यामि कन्या कनक संपन्ना कनकाभरणैर्युतां दास्यामुष्टवेदुभ्यं ब्रह्मलोक चिकीर्षयेत् कन्या फलङ्कृतां साध्वीं सुशीलाय सुमेधसे प्रगिदोऽहं प्रगच्छामि धर्मकामार्थसिद्धयेत् पुष्पम्बरा सर्वभूतः साक्षिण्यः सर्वदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः कन्यादानमुहूर्तः सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु शुभगुं शुभम्
प्रजापतिः सोमगुं राजानमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अतः सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कण्ठे बध्नानि सुभगे त्वञ्चैव शरदां सदा श्रीदेव्यै नमः माङ्गल्यधारणं करोमि। प्रजापतिः सोमगुं राजानमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अतः सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कण्ठे बध्नानि सुभगे त्वञ्चैव शरदां सदा भूदेव्यै नमः माङ्गल्यधारणं करोमि। माङ्गल्यधारणमुहूर्तस्सु मुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु शुभगुं शुभ। చూచి చూచి మీ పెండికి సోవాన పాడి ముగాక నీ చేతలిట్టివని మేమెంచగలమా చూచి చూచి మీ పెండికి సోవాన పాడి ముగాక నీ చేతలిట్టివని మేమెంచగలమా मदेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविद प्रसुवा चित्तं जस्वा चित्तिश्च स्वाहा आगोदं जस्वा आगोदिश्च स्वाहा विज्ञानं जस्वा विज्ञातं जस्वाहा मनस्जस्वा चक्वरेश्च स्वाहा पूर्णमादत्तस्वरदन्तरं जस्वाहा ओं भूस्वाहा ओं भुवस्वाहा ओं सुवस्वाहा ओं भूर्भुवस्वत्वादिदेन्वमग्गुस्तानमदेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवसविद प्रासावीः प्राणानायं यामस्यां सुपतिदौ श्रीनिवासस्वामिनः वैवाहिकोत्सकर्मा गोपासनाख्यो लाजहोमं करिष्ये दितेन मन्यस्वा नमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसविद प्रसुवा इमान् लाजानमित्यभिकार्य इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात् तदग्निर्णमन्यता यन्नाद्रवब्रोदेज्ञो लाजानावपन्ति दीर्घायुरस्तु मे पदरे दन्ता ज्ञातजो मम स्वाहा इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात् तदग्निर्णमन्यता यन्नाद्रवब्रोदेज्ञो लाजानावपन्ति दीर्घायुरस्तु मे पदरे दन्ता ज्ञातजो मम स्वाहा इमां लाजानावपामि समृद्धिकरणान् मम तुभ्यं च संवदनात् तदग्निर्णमन्यता यन्नाद्रवब्रोदेज्ञो लाजानावपन्ति दीर्घायुरस्तु मे पदरे दन्ता
ज्ञातजो मम स्वाहा ओम भू स्वाहा ओम भुव स्वाहा ओम सुव स्वाहा ओम भूर्भुवस्वस्मादितेन्वमग्गुस्ताः अनुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवदविदप्रासावीः प्राणानायं यामस्यां स्वदिदो श्रीनिवासस्वामिनः वैवाहिकोत्सकर्मा गोपासनाख्यो सर्वदोषप्रायश्चित्तार्थम् अतो देवादविष्णुं होष्ये अदितेन मन्यस्वा नमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवदविदप्रसवा ओं मतो देवावन्दनाय दविट्टर्विचक्रमे पृथिव्या सप्तधाम विस्वाहा इदं विट्टर्विचक्रमे त्रयधानतदेवदं समूढमस्य भागं श्रेय स्वाहा त्रीणि पदा विचक्रमे विट्टर्गोपादाब्जः उदो धर्माणि धारयन् स्वाहा विष्णोकर्माणि पश्यतगितो व्रतानि पस्पसे इन्द्रस्य यज्ञस्य गा स्वाहा तद्विष्णोः परमं पदकं तदा पश्यन्ति सूर्यः दिवे वदक्षरादग्गुस्वाहा तद्विप्राजो वण्यवोजा कृपाकुं तस्यमिन्ददे विष्णोर्गत्परमं वदग्गुस्वाहा ओं भूस्वाहा ओं भुवस्वाहा वकुं सुवस्वाहा ओं भूर्भुवस्वस्वादितेन्वमग्गुस्ताः अनुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवसमिधप्रासामेहि प्राणानां जांस्यां स्वदितो श्रीनिवासस्वामिनः वैवाहिकोत्सकर्मोपासनाख्यो उपरिट्टादन्तो होमं करिष्ये दिनेन मन्यस्वा नमतेन मन्यस्वा सरस्वतेन मन्यस्वा देवसमिधप्रसुवा यदस्सकर्मणोत्तरेरिचं विद्वान्योनिमिहाकरम् अग्निस्वचुटुकुर्विद्वान् सर्वग्गुसुकृतं करोतु स्वाहा अग्नये एष टौर्दाउदेनां कामानाकुन्तमद्दैत्रे स्वाहा अग्नये स्वाग्नेनादाय स्वाग्नेन पतये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यो स्वाहा सर्वाभ्यो देवताभ्यो स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानादिष्टं दैवतममुष्मै स्वाहा अग्नये एष टकृते स्वाहा वास्तुपदे नमो वास्तुपतये स्वाहा यन्म आत्माबोधग्नितत्पुरनागाः जातवेदावचरणे स्वाहा पुनरग्निचक्षुरदान् पुनरिन्द्रो बृहस्पतिः पुनर्मे सुमायिमाचक्रादित्यपक्षो स्वाहा इष्टेभ्य स्वाहा वषडनिष्टेभ्य स्वाहा बृहज्जुरित्यै स्वाहा विष्कृत्यै स्वाहा दौराध्यै स्वाहा दैवीभ्य स्वाहा तनूभ्य स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा एदोषेति देवहि स्वाहा समिदसे तेजोसे तेजोमयदे स्वाहा यमस्य दे मृत्योर्मवायि स्वाहा सोमस्य दे चित्तं मे वायि स्वाहा वाजोर्दे मे प्राणान्मे वायि स्वाहा ब्रह्मणो दे मे बुद्धिं मे वायि स्वाहा सप्तदे अग्ने समिद सप्तदीप्मा सप्तऋषग सप्तधाम प्रियाणि सप्तहोत्रा तत्पदात्वा जन्त सप्तजोनिर्रार्पणस्वा कृते न स्वाहा अग्निर्भुक्तः स्वाहा वेदर्भुक्तः स्वाहा ज्योर्भुक्तः स्वाग्निर्झेर्णं वेदिर्झेर्णं ज्योर्झेर्णं मृदवे झेर्णम् ओषणाप्तरस्यैव झेर्णः स्वाहा ऋतदान विद्मानट्टु भृतेन पूर्णमाहुतञ्जुहो मनसा प्रजापतये स्वाहा आद्यशेषम् इन्द्राय जहोमि स्वाहा अग्निसृप्यतो वेदसृप्यतो जोसृप्यतो पृथ्वीसृप्यतो ब्रह्माद्या सृप्यन्ताम् अदितेन्वमग्गुस्ताः अनुमतेन्वमग्गुस्ताः सरस्वतेन्वमग्गुस्ताः देवसविद प्रासावीः आवाहिकदेवताभ्यो नमः यदा सुमदास्तान् प्रवेशयामि क्षमणार्थं क्षमाय पुनरागमनाय पवित्रमसु पवित्रं मे भोजास्मा सर्वं मे भोजास्मा अक्षतमक्षत्येजोहोमि अक्षरमा मे श्रेष्ठां प्राच्यां दक्षिणायां मुद्राजाम् ऊर्ध्वाजां मदराजामार्जयन्तां पश्चिमतः परिधिमपनज सर्वान् प्रजमोह्य ग्रन्थिं विसृज्य प्रोक्ष्य आप्यायन्तामिति जुहोति आप्यायन्तामापवोषधजो मरुदां वृषस्वदतो न विट्टिमेरय स्वाहा शुद्ध्यन्तां देवसदनकं शुद्ध्यन्तां देवसदनम् भूतिस्मातेर्लभते नित्यगुं सर्वयज्ञकृतं भवेत्
अग्निर्मारुतजोर्भूतिः आदित्यस्वो नमः त्रयाजुषं जपदग्ने कश्यपस्य त्रयाजुषं यद्देवानां त्रयाजुषं तन्मे अस्तु त्रयाजुषं दीर्घायुत्वाय बलाय सदाय सदन्त वर्चसे त्रयाजुषम् अभोजुट्टामजोपवस्थानवूर्जे ददातर महेरणाय दक्षसे यो वस्त्रवतमोरदस्तस्य पादगधेनः पुषदेरव मातरः तस्मारङ्गमामभोजद्दक्षजाय जन्मदा आपो जनगदाजनः मंत्रहीनं क्रियाहीनं भक्तिहीनं कृतासनायत् कृतन्तमजाते वा परिभुवनस्वदश्च वै प्रायश्चित्तानि शेषाणि होमकर्माण्यवान् वै तानि शेषाणि शेषेण श्रीकृष्णा स्मरणं पदं कायेन वाचा मनसेन्द्रिये वा बुद्धात्मना वा प्रकृते स्वभावात् करोमि यद्दशकलं परस्मै श्रीमन्नारायणाय समर्पयामि ब्रह्मणे नमः सोमाय नमः पुनर्पादर्घ्यं समर्पयामि ब्रह्मणे नमः सोमाय नमः यदा सुमदास्थानं प्रवेश्यामि शोभनार्थं क्षेमाय पुनरागमनाय च अग्निपुरुषाय नमः गुलोपहार निवेदयामि आद्योपहारं समर्पयामि सर्वं श्री भूमिनीला समेत श्री श्रीनिवासार्पितमस्तु
తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే